वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। महोदय अस्तु, सप्ताहे वयं तत्पुरुषसमासस्य विषये किञ्चित् ज्ञानं प्राप्तवन्तः। प्रथमा तत्पुरुषः इत्यपि अधीतवन्तः। अद्य वयं द्वितीया तत्पुरुषः तृतीया तत्पुरुषः च विषये पठिष्यामः, विषयोः पठिष्यामः। तस्मात् पूर्वं प्रश्नाः सन्देहाः सन्ति वा? महोदय वदतु। गतकक्ष्यायाः स्लैड् डेक् मध्ये एकः सन्देहः। I think it is not the last one but the previous class, the one before that, 2 weeks ago, the slide deck ekakshanam yeah, slide 9 not 9, 6, and which class is that? I think it is 18 class. अष्टादश स्लैड् एव अस्ति अत्र। Yeah. Slide. Okay. But it is vigraha. It's a nai bahuvrihi samasah. Vigraha vakye पूर्वपदम् अकारः वा अन् इति वा भवति इति लिखितं। विग्रहवाक्ये विग्रहवाक्ये अविद्यमानम् एव भवति किल। समस्तपदे अकारः वा अन् इति वा भवति, न तु विग्रहवाक्ये। आमां सत्यं, टङ्कणदोषः। उत्तरपदं सुबन्तमेव। आं सत्यं सत्यं। उत्तरपदस्य वा अन्यत्र इति समस्तपदे दृश्यते। सत्यं। सम्यक् वा इदानीं? अस्तु, अन्ये प्रश्नाः सन्ति वा? न महोदय। अस्तु अस्तु, यथा मया उक्तं, गतसप्ताहे वयं तत्पुरुषसमासस्य विषये किञ्चित् परिचयं प्राप्तवन्तः। समासानां प्रभेदाः के? का वक्तुमिच्छति? महोदय नमस्ते। तत्पुरुषसमासः बहुव्रीहिसमासः द्विगु वा द्वन्द्व वा? So there are 4. What is that?
अव्ययी अव्ययी भावः, then tatpurusha, then bahuvrihi and द्वन्द्व समासः. उत्तमम् तत्पुरुषसमासे कस्य पदस्य पदार्थस्य प्राधान्यं भवति तत्पुरुष समासे it is हर्ष महोदय भवती वदतु उत्तरपदस्य उत्तरपदस्य रुक्मिणी महोदय द्वन्द्वसमासे द्वन्द्वसमासे प्रभेदाः सन्ति परन्तु सर्वेषां पदानां पदार्थस्य कस्य उत्तरपदस्य च पूर्वपदस्य च उभयपदयोः प्राधान्यम् उत्तमं राजश्री महोदय बहुव्रीहौ कथं भवति नमस्ते महोदय नमस्ते बहुव्रीहौ अन्यपदार्थस्य प्राधान्यं भवति उत्तमं रोहिणी महोदय अव्ययी भावे नमस्ते महोदय नमस्ते अव्ययी भाव अव्ययी भावः पूर्वपदस्य सत्यं पूर्वपदार्थस्य प्राधान्यं भवति उत्तमम् अस्तु तदनन्तरं तत्पुरुषसमासस्य प्रभेदाः के महोदय can I वदतु संस्कृते वक्तुं प्रयत्नं करोतु महोदय महोदय सामान्य तत्पुरुष समासः कर्मधारय द्विगुः नै प्रवृत्तयः अत्र द्विगुः इति तत्पुरुषस्य एकः प्रभेदः एव कुत्रचित् तु द्विगुसमासः कर्मधारयसमासः समासस्य प्रभेदः इव ते दर्शयन्ति so some books have 6 types of samasas because they include karmadharaya and dvigu as separate परन्तु द्वयोः अपि उत्तरपदस्य प्राधान्यं भवति अतः ते अपि तत्पुरुषस्य प्रभेदाः एव अस्तु हर्ष महोदय सामान्यतत्पुरुषस्य पुनः प्रभेदाः के प्रथमा तु सप्तमपर्यन्तं प्रथमा तत्पुरुषा द्वितीया इत्यादि प्रथमा तत्पुरुषस्य नाम अन्यनाम अस्ति कः नाम किम् अस्ति एकादेशः सत्यम् एकादेशी एकादेशः इत्युक्ते किम् प्रथमा तत्पुरुषसमासं किं बोधयति किं सूचयति कस्य विषये अस्ति उदाहरणं भागं सत्यं भागं सूचयति प्रभेदः भागम् इत्यादि एकादश इत्युक्ते भागं प्रभेदम् इत्यादि
किमित्युक्ते पूर्वं कायस्य अपरं गृहस्य अत्र पूर्वा अपरा इत्यादीनि पदानि भागं कस्यापि अङ्गस्य वा अवयवस्य भागं करोति। अर्धं मासस्य अर्धभागम्, अर्धं मासस्य अर्धमासम् एवम्। अस्तु, तदनन्तरं वयं प्रथमा तत्पुरुषस्य नियमद्वयं दृष्टवन्तः। प्रथमनियमे पूर्व अपर अधर उत्तर अर्ध एतानि पदानि अवयववाचक षष्ट्यन्तं सुबन्तेन सह समस्यते। अत्र प्रथमा तत्पुरुषे एव उत्तरपदं षष्ट्यन्तं भवति। अन्येषु प्रभेदेषु पूर्वपदं द्वितीया तृतीया इत्यादि विभक्त्यां भवति, उत्तरपदं प्रथमा विभक्त्यां भवति। प्रथमा तत्पुरुषे एव उत्तरपदं षष्ठी विभक्त्यां भवति। तदनन्तरं वयं केचन नियमाः दृष्टवन्तः। तत्पुरुषसमासस्य लिङ्गं वचनं च उत्तरपदस्य लिङ्गं वचनं अनुसृत्य भवति। पूर्वपदे यदि नकारान्तं प्रातिपदिकं भवति, समस्तपदे नकारस्य लोपः दृश्यते। तदनन्तरम् उत्तरपदे यदि रात्रि शब्दः अस्ति चेत् समस्तपदे पुल्लिङ्गरूपं धारयति। उत्तरं रात्रेः उत्तररात्रः इति भवति। अद्य द्वितीया तत्पुरुषसमासस्य विषये किञ्चित् ज्ञानं प्राप्नुमः। रोहिणी महोदय, कृपया पठतु। अस्तु महोदय। द्वितीया तत्पुरुष समासः द्वितीया विभक्त्यन्तं सुबन्तं श्रुत अतीत पतित गत अत्यस्त प्राप्त आपन्न शब्दैः समस्यते। कः अर्थः? पूर्वपदं किं भवति अत्र? पूर्वपदं श्रित अतीत पतित गत अत्यस्त प्राप्त आपन्न इति शब्दे। तत् उत्तरपदं भवति। पूर्वपदम् एवं द्वितीया विभक्त्यन्तं सुबन्तं। तत्र द्वितीया तत्पुरुषा, तृतीया तत्पुरुषा, चतुर्थी, पंचमी, षष्ठी, सप्तमी पर्यन्तं पूर्वपदं द्वितीया विभक्ति, तृतीया विभक्ति, चतुर्थी विभक्ति एवं भवति। उत्तरपदं सुबन्तं भवति, प्रथमा विभक्त्यां भवति। एतत् नियमः, एषः नियमः। पूर्वपदं किमपि द्वितीया विभक्त्यन्तं सुबन्तम्। उत्तरपदं तु श्रिता नो चेत् अतीता नो चेत् पतिता गता अत्यस्ता प्राप्ता आपन्ना इत्यादीनि पदानि भवितुम् अर्हन्ति। ते एव। श्रिता इत्युक्ते किम्? अहं न जानामि महोदय। Seeking. आश्रिता, श्रिता, श्रिता, आश्रिता, शरणं पृष्टः इत्यर्थः। अतीता इत्युक्ते Beyond or outside of. Past. संस्कृते प्रयत्नं करोतु।
भूत भूतकाले भूतकाले भूतकाल न अतीत Atita is beyond. अतिक्रम्य Beyond. सत्यम् अतिक्रम्य Atikrama. पतित Fallen. Oh, I mean, गत अत्र That is gone by. गमनार्थकपदम् एतत् गत इति भूत इति न गमनार्थकपदं गत्यर्थकपदम् अत्यस्त अस्तु प्राप्त वयं दृष्टवन्तः इतः पूर्वं obtained. रीच्ड् इत्यर्थः प्राप्तोदकः ग्रामः यं ग्रामं उदकं प्राप्तं so that grama to which water has reached बहुव्रीहि समासं दृष्टवन्तः किल तत्र प्राप्त इति पूर्वपदे अस्ति अत्र प्राप्त इति उत्तरपदे अस्ति आपन्न अस्तु अहम् उदाहरणं दर्शयामि तद्वारा अर्थः कः इति वक्तुं प्रयत्नं करोतु Apanna, I think, is reached. Apanna is having reached or something like that. अस्तु उदाहरणं दृष्ट्वा पुनः प्रयत्नं करोतु रुक्मिणी महोदय प्रथमं अस्तु रोहिणी महोदय एतत् अभवत् रुक्मिणी महोदय द्वितीयान्तं सुबन्तं प्लस अधिकं श्रुत अतीत पतित गत अत्यस्त प्राप्त आपन्नः कृष्णं श्रुतः कृष्णाश्रितः दीर्घः न ह्रस्वः कृष्णश्रुतः कृष्णश्रुतः अत्र पूर्वपदस्य विभक्तिः का विभक्तिः द्वितीया विभक्तिः उत्तरपदं श्रितः इति अस्ति कृष्णं श्रितः कृष्णश्रितः अर्थः कः उत्तरपदम् आश्रितः श्रित द्वयोः अपि वक्तुं शक्यते पर्यायपदानि ते पर्याय but if it is आश्रितः चेत् it's कृष्णाश्रितः तदपि सत्यम् अत्र अर्थः कः कृष्णं श्रितः कृष्णश्रितः इत्युक्ते कृष्णस्य पालनम् आश्रितः or reaching Krishna to or seeking out to Krishna to वाक्ये उपयोगं करोतु कुचेलः कृष्णाश्रितः कृष्णश्रितः कृष्णस्य शरणं पृष्टः उत्तमम् हर्ष महोदय दुःखम् अतीतः दुःखातीतः अर्थः कः beyond sorrow but in Sanskrit कष्टेन दुःखम् अधिगम्य कुत्र Duknamagnaः. मग्नः न Duknamagnaः. no not मग्नः not it is beyond means sorrow is so increased that now it is beyond so अधिगम्य इत्यपि वक्तुं शक्यते वाक्ये प्रयत्नं करोतु
कुन्ता माता दुःखातीत भवति. कुन्ता इत्युक्ते किम्? कुन्ता is कुन्ती माता. कुन्ती पाण्डवस्य कुन्ती माता. माता दुःखातीता, right? Right, दुःखातीता भवति. गान्धारी प्रायः उचितं भवेत् किल? आम्. कौरवाणां मरणानन्तरं गान्धारी दुःखातीता, बहुकालानन्तरं. So after Kauravas died, after a very long time, she became dukkhatita. Immediately she curses Krishna, no? So she is not dukkhatita at that time. Right. Mahodaya, see, Bhagavan or Brahman say Gunatitaha iti vivaranam asti. साधुः विषये वक्तुं शक्नुमः. गुणातीतः, गुरुः विषये अपि वक्तुं शक्नुमः. रामु महोदय कृपया वदतु. गान्धारी विषये गान्धारी दुःखात् निमग्नः न अतीतः. Immediately दुःखमग्नः, दुःखे निमग्नः. But she never crossed over that. Fine, you are right. Fine. अस्य संदर्भे ज्ञानिनः प्रायेण दुःखातीतः भवति. उत्तमम्. ज्ञानी दुःखातीतः अस्ति, सुखातीतः दुःखातीतः च अस्ति. सत्यम्. उत्तमम्. पतिता, रामु महोदय भवान् प्रयत्नं करोतु. कूपं पतितः, कूपपतितः इत्युक्ते किम्? Fallen into well. अत्र पश्यन्तु, आङ्ग्लभाषायाम् in the well, so कूपे पतितः इति न, कूपं पतितः, कूपपतितः. वाक्यं रचयतु. Sorry, शिशुः कूपे पतितः. That's what I'm saying. It is not kupe patitaha. In English, yes, kupe, it will sound like kupe. Samskrite kupam patitaha, kupa patitaha. Shishu kupa patitaha. Gata. Patitaha, man has fallen into the well. That's what. In English, they're all saptami vibhakti suchayanti. Samskrite kupam patitaha. Dvitiya vibhakti. Dvitiya vibhakti. That is what this says, right? Dvitiyantam subhantam purvapadam is Dvitiya. Okay. Madhumati Mahoday. Gramam gatah, gramagatah. The one who has gone to the village. Gramagatah Ramaha Mitram Pashyati. Uttamam. Ramnarayan Mahoday. मार्गम अत्यस्तः, मार्गात्यस्तः. मार्गम अत्यस्तः, अत्यस्तः इत्युक्ते crossed. कोशे संस्कृते तस्य पर्यायपदं किम् अस्ति इति अहं यः प्रायः तरणं कृत्वा तत् having surpassed, overcome.
transcended. Satyam. Satyam. Is this the same as Atita? Samani Paryaya Similar, Padam? This kind is of, no, kind of. no, but I think, Mahodaya, I think this is more physical and that is more psychological or mental. The Hmm. earlier one, Hmm. dukkha titaha is more psychological. Hmm. परन्तु प्रायः सर्वत्र अपि एकम् एकस्मात् क्षेत्रात् अन्यस्मिन् क्षेत्रे किमपि गमनकार्यम् अस्ति सर्वेषु पदेषु अपि उत्तमं साधारणतया गत्यर्थकधातुः सर्वदा द्वितीयान्तं गत्यर्थकपदार्थाः द्वितीयान्ते सन्ति किल अहं ग्रामं गच्छामि ग्रामे गच्छामि न मन्दिरं गच्छामि एवं सत्यं Mahodaya Ramnarayan's ध्वनि न श्रूयते. किञ्चित् उच्चैः वदतु महोदय मया उक्तं महोदय सर्वेषु पदेषु अपि प्रायः एकस्मात् क्षेत्रात् अन्यस्मिन् क्षेत्रं तत्र अन्यं क्षेत्रं गमनकार्यम् अस्ति सत्यं सर्वेषु पदेषु अपि सूचयति एकरीत्या वा अन्यरीत्या वा तद् सूचयति उत्तमम् उत्तमम् अतः एव साधारणतया द्वितीया विभक्ति गत्यर्थक धातुविषये सन्ति किल Mahodaya, एकस्मिन् क्षेत्रे from one to another kshetram is more physical. I think no yeah these also indicate more of a mindset. अस्तु एवमपि चिन्तयितुं शक्नुमः तत्र क्षेत्रम् इत्युक्ते फिजिकल एव न फ्रॉम वन टू State of mind also. अस्तु चैत्र महोदय शाला प्राप्तः सः शाला प्राप्तः बालकः इति वक्तुं शक्यते वा आम् सत्यम् अत्र समस्तपदे एकं वैशिष्ट्यम् अस्ति बहुव्रीहिसमासस्य अपेक्षया किमस्ति अत्र समस्तपदे पूर्वपदस्य किं रूपमस्ति पूर्वपदम् अत्र द्वितीया विभक्त्याम् अस्ति सत्यं समस्तपदे किम् अस्ति पूर्वपदम् प्रातिपदिकरूपं बहुव्रीहौ किं भवति बहुव्रीहौ यदि पूर्वपदं शाला अस्ति चेत् समस्तपदे किं भवति पुल्लिङ्गरूपं शाल शाल अत्र शाला एव तिष्ठति ह्रस्वत्वं न आगच्छति अत्र Mahodaya, all the words are like tapratyaya. सत्यम् उत्तमम् एक्सलेंट ऑब्जर्वेशन अग्रे अग्रे तदेव अहं दर्शयामि उत्तमम् राजश्री महोदय संशयम् आपन्नः संशयापन्नः किञ्चित् शनैः श्रूयते महोदय उच्चैः वदतु संशयम् आपन्नः संशयापन्नः इत्युक्ते किं संशयं प्राप्तवान्
न संशयस्य दूरीकृतः दूरम् अभवत्, no longer in doubt. So this is a special prayoga in Sanskritam, samshayapannaha iti. Oh. So here apanna is not used in the sense of what you said. It is used in the sense of the doubt has been clarified ityarthaha. Gone beyond the doubt. Not reached, not received a doubt, but the opposite of that. This is a special prayoga. Astu, abhyasan Vishesha kurmah. Mahodaya, so Vishesha Prayoga for this Samshayapana. Samshaya iti. Okay. Samshayapana. Astu. Vishnu Sahasraname, the Vishnu Sahasranama shloke, this other apannaha, I forget the whole thing. This word comes, but I don't remember. Satyam. Agre pashyamaha. Mahodaya, all upapatitaha, gramagataha, margastyastaha, all of these are visheshana. No. Gramam iti ditya vibhakti, gataha prathama vibhakti. So remember the general. Gramagataha. This is Gramagataha balaha. So Gramagataha balaha, Shala praptaha Neela, or Samshayatpannaha Krishnaha. So all of that looks like it's a Vishesha Visheshanam. They are not necessarily Visheshana Vishesha. Agre abhyasam kurmaha, it will become clear. Rohini Mahodaya, atra vakyam diyate samasta padasya vigraha vakyam vadatu. Hanuman Ramashritah. Hanuman Ramam Shritah. Satyam. Ramam Shritaha, Ramashritah. So he took the ashraya of Rama, Angla Bhashayam. Rukmini Mahodaya. Yogi sarvatitaha bhavati. Sarvam atitaha. Prathama purvapadam ditya vibhakti, uttarapadam prathama vibhakti. Sarvam atitaha sarvatitaha. Mahodaya. Mahodaya. Okay. Makara lopaha and then savarna dirgha samni. Asti. Sarva pratipadikam. Sarva and then atitaha, so sarvatitaha. So okay. Harsha Mahodaya. कूपपतितं बालकं सः रक्षितवान् कूपं पतितः तं कूपं पतितः तं उत्तमम् मधुमती महोदय परीक्षात्यस्तः छात्रः संतोषम् अनुभवति परीक्षां त्यस्तः छात्रः संतोषम् अनुभवति उत्तमम् रामु महोदय गृहप्राप्ता छात्रा सुप्तवती गृहं प्राप्ता उत्तमं गृहं प्राप्ता गृहप्राप्ता
चैत्र महोदय। शिक्षकस्य पाठनेन छात्रस्य संशयापन्नः अभवत्। संशयापन्नः संशयम् आपन्नः सत्यं। आपन्नः महोदय, is it छात्रः संशयापन्नः अभवत्? छात्रः सत्यं। छात्रस्य संशया आपन्ना अभवत् इति कथितुं शक्यते वा? संशयापन्ना। संशया आपन्ना. That's all there is to Ditya Tatpurusha. Very straightforward. So just these 1, 2, 3, 4, 5, 6, 7. Remember the 7 padas that can be in the Uttara pada. And Purva pada is always in Ditya Vibhakti. So is just those 7 or Those no? 7. There may be a few more, 2 or 3 more. They are not frequently used, but Tatpurusha Samasa is very, very easy, but it has a lot of niyamas, only lot of restrictions on what the Purva Pada can be, what the Uttara Pada can be. So that is where the challenge comes. We have to remember all those niyamas. So, agre Trutiya. Avagamanam sulabham, but smaranam कठिनम्. अस्तु, तृतीया तत्पुरुषस्य विषये पठामः। अत्रापि बहवः नियमाः सन्ति। संक्षिप्तरूपेण एव वयं पठामः। कोविदपरीक्षार्थं तु अतिन्यूनम् अस्ति। एतत्तु ज्ञानार्थं श्लोकानाम् अवगमनार्थं वयं किञ्चित् अधिकं पठामः, परन्तु परीक्षार्थं तु एतत् सर्वं न आवश्यकम्। वयं परीक्षार्थं न पठामः, अतः एव एतत् किञ्चित् अधिकं ज्ञानं प्राप्नुं प्रयत्नं कुर्मः। राजश्री महोदय, प्रथमः नियमः अस्ति, कृपया पठतु। तृतीया तत्पुरुष समासः तृतीया विभक्त्यन्तं पदम् पूर्व सदृशार्थक सम ऊनार्थक कलह निपुण मिश्र शब्दैः समस्यते। महोदय, किञ्चित् उच्चैः वदतु, नो चेत् मैक् इत्यस्य समीपम् आगच्छतु। इदानीं श्रूयते वा? अस्तु, श्रूयते। पूर्वपदं किं भवेत्? पूर्वपदं पूर्व सदृशार्थक No, Tritiya Vibhaktiyam. Remember, in all Samanya Tatpurusha, the Purva Pada is in the appropriate Vibhakti. So there shouldn't be any confusion about that. Purva Pada is in Tritiya Vibhakti. Uttara Pada, Uttara Pade yete etani padani bhavitum arhanti. Anyani api padani santi, parantu te वयं न तेषां विषये वयं न पठिष्यामः। किमित्युक्ते तेषाम् उदाहरणानि न्यूनानि सन्ति। They are not commonly used. These are the more commonly used uttara padas. Purva इत्युक्ते पूर्व दिशि दिक्। अत्र दिक् न, पूर्वं, इतः पूर्वम् एवम्। इतः
पुरा पुरा सदृश समम समानार्थक सम ऊन इत्युक्ते नार्थक Is it less? Padon. पादोन So what do we tell that in Sanskrite पर्याय पदम ऊन न्यून न्यूनम हाँ। न्यूनम किं रामनारायण महोदय हीन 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 सत्यं कलह कलह पर्यायपदम् अर्थं जानामि महोदय किन्तु अर्थः कः कलहम् इत्युक्ते kind of confusion or bringing about अत्र फाइट इति अस्ति fight पर्यायपदं किमस्ति पश्यामः युद्धं विवादः विवादः अस्तु निपुण दक्षः उत्तमं मिश्र मेलनं मिश्राभ्यासः यूसेज सम्यक् एव अर्थः कः मिश्राभ्यासः इत्युक्ते किम् exercise, mixed exercise from various things. संस्कृते मेलनं कृत्वा अभ्यासं करणीयम् इति मिश्राभ्यासः अन्यानां विविधानां पदार्थानां मेलनम् अस्तु पठतु राजश्री महोदय मासेन पूर्वः मासपूर्वः वाक्यप्रयत्नं करोतु अहं मासपूर्वं मुम्बैनगरं गतवती सम्यक् वा सम्यक् यदि भवती डिसेम्बर् मासे वा तत्र गतवती चेत् सत्यम् एवमेव उत्तमं तं सत्यं महोदय प्रश्नः महोदय श्रूयते किम् वदतु पृच्छतु महोदय पूर्व इति साधारणतया प्रथमा तत्पुरुषविषये अस्माभिः पठितं किल पूर्व अपर अधर उत्तर इति तत्र किञ्चित् भ्रमः सञ्जायते पूर्वं मासस्य पूर्वमासः तत्र सत्यं तत्र इत्युक्ते अस्तु वदतु क्षम्यतां पूर्व is पूर्वपदं there here it is उत्तरपदं महोदय कृपया संस्कृते प्रयत्नं करोतु कृपया तत्र पूर्व इति पूर्वपदं मास इति उत्तरपदे अस्ति षष्ठी विभक्त्याम् अस्ति अत्र किञ्चित् क्रमः भिन्नः पूर्वपदं तृतीया विभक्त्याम् अस्ति पूर्व इति पदः
पूर्व इति पदम् उत्तरपदे अस्ति, प्रथमविभक्त्याम् अस्ति। प्रायः अर्थं समानमेव तत्रापि। एवं वा? पूर्व न क्षम्यतां, न, तत्र पूर्वभागं क्षम्यताम्। पूर्वभागं भागं, तदेव। yeah, okay. एतत्तु गतमासः। गतमासः, सत्यं सत्यं। रोहिणी महोदय। मात्रा सदृशी, मातृसदृशी। इत्युक्ते किम्? माता इव। माता इव, उत्तमं। वाक्ये प्रयत्नं करोतु। मम अग्रजा मातृसदृशी एव। उत्तमम् उत्तमम्। अस्तु, प्रशांत महोदय। प्रशांत, अस्तु। शारदा वदतु। पित्रा समः, पितृ समः, मम भ्राता, मम भ्राता पितृ समः मम अस्ति। सत्यं, मम भ्राता पितृसमः अस्ति। उत्तमम्। रामनारायण महोदय। एकेन ऊना, एको न, अत्र एको न विंशतिः। उदाहरणं दीयते, भवान् एकम् अन्यम् उदाहरणं ददातु। अङ्गेन ऊना, अङ्गो न। किं पुनः वदतु? अङ्गेन, शरीरस्य अङ्गेन ऊना, अङ्गो न, अङ्गोनः। वाक्ये कथं भवति? धृतराष्ट्रः अङ्गोनः। ओ एवं वा? उत्तमम्। अस्तु, शारदा महोदय। वाचा कलह, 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 कलहः। वाचा कलहः इत्युक्ते किम्? वाक् इति प्रातिपदिकं, तस्य तृतीया विभक्तिरूपं वाचा अस्ति। वाक् इत्युक्ते स्पीच्। सो तृतीया विभक्ति by speech, with speech. कलह fight. ओ कलह, ओके ओके। वाक् कलहः। अत्र सति वाक्कलहः। वाक्कलहः, सत्यम्। Same as वाग्वादं महोदय। वाक्कलहः। कलियुगे कलहः भवति। सम्भाषणं मध्ये जनाः सम्भाषणं मध्ये वाक्कलहः आसीत्। जनानां सम्भाषणमध्ये वाक्कलहः आसीत्।
उत्तमम्। वाक्कलहः हा। कलहं कलहः आसीत्, सत्यं। उत्तमं। महोदय, वदतु। वाग्वादम् is the same thing as वाग्कलहः. किं किं? वादं, विवादं, वादं, सत्यं। वादं, हर्षमहोदय किमपि उक्तवती वा? कलियुगे वाक्कलहः अधिकं भवति। कुटुम्बे वाक्कलहः मा भवेत्। आम्। रुक्मिणी महोदय। आचारेण निपुणः, आचारनिपुणः। मम गुरुः आचारनिपुणः अस्ति। अस्तु। रामु महोदय। गुडेन मिश्रः। गुडेन। गुडेन मिश्रः। पायसं गुडेन मिश्रः भवति। गुडमिश्रः भवति। गुडमिश्रः भवति। उत्तमम्। अत्र एवम् अस्ति। तृतीयाविभक्त्यान्तं पदम् इत्युक्ते पूर्वपदं तृतीयाविभक्ति, उत्तरपदं पूर्व, सदृश, सम, ऊन, कलह, निपुण, मिश्र। द्वितीयः नियमः अस्ति। चैत्र पृच्छतु महोदय। क्षम्यतां, तत्र आचारेण निपुणः अस्ति किल? साधारणतया वेदे पण्डितः, वेदे निपुणः इति सप्तम्यन्तम् एव भवति किल, न वा? कदापि दृष्टं मया, परन्तु प्रायः एतदपि भवति। निपुणशब्दस्य सप्तमी विभक्त्यन्तं भवति वा? पूर्वपदं सप्तमी विभक्त्यां भवति इति। Right, that's what. आम्, तत्र कोविदपुस्तकस्य 24 पृष्ठे तत्र तैः दत्तमस्ति वीणावादने निपुणः, वीणावादननिपुणः इति सप्तमी तत्पुरुषः स्वीकृत्य तत्र नियमः दीयते वा सप्तमी तत्पुरुषस्य? न, तत्र ते तु नियमः न ददतः किल। साधारणतया तत्र ते केवलं उदाहरणमेव ते साधारणतया ते ददति। सत्यं। नियमः न दृश्यते अत्र, परन्तु वीणावादने निपुणः, वीणावादननिपुणः इति सप्तमी तत्पुरुषे अस्ति। पृष्ठसङ्ख्या तु अस्तु अस्ति, अहं पश्यामि। सप्तमी प्रायः उभयोरपि समीचीनमिति। सप्तमी तत्पुरुषे अपि प्रवीण, पंडित, कुशल, निपुण इत्यादि पदानि सन्ति। शास्त्रेषु निपुणः, शास्त्रनिपुणः, वेदे पंडितः, वेदपण्डितः इत्यादि। द्वौ अपि तृतीया विभक्ति सप्तम्यन्तं तृतीयान्तं, both are correct. द्वितीयः नियमः अस्ति। चैत्र महोदय भवती पठतु। कर्तृ तृतीयान्तं वा करण तृतीयान्तं पदं त प्रत्ययान्तेन प्रायः समस्यते।
तो प्रत्ययान्तेन प्रायः कर्तृ करण पूर्वपदं किं भवेत्? कर्तृ कर्तृपदं कर्ता तृतीयान्तकर्ता तृतीयान्तकर्ता करण तृतीयान्तकरण करण इत्युक्ते साधना और मीन्स साधनं निमित्तम् उत्तमम् निमित्तम् कर्ता नो चेत् करण तृतीयान्तं भवति पूर्वपदे उत्तरपदे तदा त प्रत्ययं आम् उदाहरणं पश्यामः पठतु हरिणा त्रातः हरित्रातः अत्र कर्ता कः कर्ता हरिणा हरिः हरिः कर्ता तृतीया विभक्त्यां हरिणा भवति त्रातः त प्रत्ययः इत्युक्ते कः कः हरिः त्रायते one who saves or protects or helps to cross helps to cross satyam harihi so basically Bhagavan helped by harihi harina right so उत्तमं सत्यं सत्यम् एकमन्यमपि पठतु नखैः भिन्नः नख भिन्नः सो अत्र नखं प्रायः प्रातिपदिकं नखं does that mean nails महोदय अत्र भिन्नः शूर्पणखा वयं दृष्टवन्तः शूर्पणखा हिरण्यकशिपु Yeah, Narasimha, no. No, let the speaker speak. भिन्नः अत्र तो प्रत्यय किन्तु अर्थं न भिद्यं भवति किं छिन्नः छिन्नः ओके टेर अपार्ट और आङ्ग्लभाषायां टेर अपार्ट सत्यं टेर अपार्ट छिन्नति सो नखैः छिन्नति अस्तु उदाहरणवाक्यं वदतु नख भिन्नः नखभिन्नः मार्जालः मूषक नखभिन्नः मार्जालः I don't know महोदय I'm just guessing वदतु प्रयत्नं करोतु नखभिन्नः मार्जालः किं करोति मूषकं खादति तत्र कः भिन्नः मार्जालः वा मूषकः वा मूषक नखभिन्नः नखैः भिन्नः नखभिन्नः नखभिन्नं प्रायशः नखभिन्नं मूषकं मार्जालः खादति नखभिन्नं मूषकं मार्जालः खादति अत्र मूषकस्य भिन्नत्वं भवति न तु मार्जालः आम् सत्यं सत्यम् उत्तमं राजश्री महोदय महोदय एकक्षणं राजश्री महोदय प्रशान्त महोदय पृच्छतु I didn't understand this one. Nakha bhinna, Mushaka Nakha bhinna asti.
हाँ, नखैः भिन्नः, वन जिसका क्या बोलते हैं, अलग अलग नाक है हाँ, नाखून से जिसका ये हुआ है, क्या बोलते हैं, आई डोंट नो द हिंदी पदम। नाखून अलग अलग या नहीं, वो बिल्ली जो, हाँ, व्हाट इज पंजा दैट, हाँ, द वन हुज पंजा torn apart, ओके हाँ, हाँ उधेड़ दिया जैसे अ, उधेड़ दिया या फिर मतलब उसके टुकड़े कर दिए इस हाँ, दिस सत्यम इज व्हाट सत्यम, हाँ सत्यम, बिल्ली ने उसका टुकड़ा कर दिया अपने नाखून के साथ। राजश्री महोदय। बाणेन हतः बाणहतः हाँ? हाँ, सर्वे म्यूट् मध्ये भवन्तु, राजश्रीं विहाय, राजश्री महोदयं विहाय। बाणेन हतः बाणहतः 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 न बाणहतः रावणः रणरङ्गे मृतवान्। उत्तमम्। परन्तु तत्र मृतवान् बाणहतः, दे आर् आल् इट्स् बीइंग रिपीटेटिव, राइट? He's already killed. बाणहतः इत्युक्ते he's already killed. Yes. I didn't know what to say. सत्यम्, I understand the sense in which you said it. चिन्ता नास्ति। अग्रे पठतु। रज्ज्वा बद्धः रज्जुबद्धः। रज्जु इत्युक्ते रोप। रज्ज्वा बद्धः कृष्णः नवनीतं खादितवान्। रज्जुबद्धः कृष्णः नवनीतं खादितवान्। उत्तमम्। रज्जुबद्धः। मधुमती महोदय, प्रश्नः अस्ति वा? न महोदय, बाणेन हतः बाणहतः भीष्मः विष्णुसहस्रनामं विष्णोः कीर्तिं I mean he sang the praise of Vishnu. विष्णुसहस्रनामं बोधयति किमपि। बोधयति। उत्तम उदाहरणं। नैस्, वेरी नैस्। परन्तु सः हतः न तत्र तस्मिन् समये, राइट? हतः मीन्स किल्ड, so he was not killed at that time. Defeated. I understand the sense which you are saying. रज्ज्वा बद्धः हनुमान् रावणं निन्दयति। उत्तमम्। अस्तु, अत्र राजश्री महोदय एतत् अपि पठतु। दण्डेन ताडितवान् दण्डताडितवान् इति समासः न भवति। किमर्थम्? दण्डेन ताडितवान् अत्र त प्रत्यय नास्ति। तव तु अस्ति, अतः दण्डताडितवान् इति अत्र समासः न भवति। त प्रत्यय एव अत्र। दण्डेन ताडितः इति भवति वा? दण्डेन ताडितः दण्डताडितः, सत्यम्। अस्तु, अग्रे कस्य क्रमः? रामनारायण महोदय, भवान् पठतु। तृतीयान्तः हेतुवाचकः प्रायः सुबन्तेन समस्यते। हेतुवाचकः इत्युक्ते? हेतुवाचकः इत्युक्ते
देशसेवा देशहितम् इति परन्तु Hetuvachakam, I think, is a introduction or something. So let the No, speaker no. let the speaker try now first, then others can try. हेतु इत्युक्ते लाभाय एकस्य लाभाय इति किल तदपि वक्तुं एकः अर्थः। अन्ये प्रयत्नं करोतु कोऽपि। The reason. Hetuhu could be reason, karanam. Cause or the karanam. Yeah. कारणं उत्तमं। वाक्यं दृष्ट्वा अस्तु विद्यया मान्यः विद्यामान्यः एषः पण्डितः विद्यामान्यः अस्ति। अत्र विद्यया कथं हेतुवाचकः अस्ति? लाभाय नास्ति किल? सत्यं सत्यम् अत्र विद्याकारणात् सः मान्यः। सत्यं। द्वितीयमपि पठतु। पङ्केन कलुषं पङ्ककलुषम् एतत् जलं पङ्ककलुषम् अस्ति। अस्तु सर्वं पठतु, झटिति कुर्मः। मदेन अन्धः मदान्धः दुर्योधनः मदान्धः चन्दनेन सुरभि चन्दनसुरभि चन्दनेन सुरभि इत्युक्ते चन्दनेन किं सुरभि इति चन्दनं आम् आम् सुरभि इत्युक्ते अलङ्कृतम् इति वा? न सुरभि सुगन्धं Fragrant. अस्तु। एषः वृक्षः चन्दनसुरभि। लता प्रायः वृक्षः न लता। वृक्षस्य उपरि कापि लता अस्ति, तस्य चन्दनसुरभिः अस्ति। उत्तमं। सुरभिः वा? सुरभि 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 both are correct. सुरभि अस्ति, सुरभिः अपि अस्ति। अस्तु, चतुर्थः नियमः अपि एकः अस्ति। मधुमती महोदय, भवती पठतु। तृतीयान्तं व्यञ्जनं वा मिश्रीकरणपदार्थं खाद्यपदार्थेन संस्यते। तृतीयान्तं व्यञ्जनं वा मिश्रीकरणपदार्थं खाद्यपदार्थेन संस्यते। पूर्वपदं किं भवेत्? पूर्वपदम् इस् व्यञ्जनं। व्यञ्जनम् इत्युक्ते some dish, Side dish, vegetable side. शाखा शाका खन व्यञ्जनं वा
मिश्रीकरण पदार्थं खाद्यपदार्थेन मिश्रीकरणपदार्थम् इत्युक्ते आङ्ग्लभाषायां वक्तुं शक्यते वा? वदतु। मिश्रीकरण is some joined or together. एवं न The word is किमपि खादनविषये अस्ति mixed with. चित्रान्नं मिश्रान्नं चित्रान्नं Mishranam, that chitranam. which Mixed with. that no mixed with खाद्यपदार्थं Khadya, खादन food, annam, kadana vishayam. Kadana vishayam. पठतु। Dadhna odanaha. Dadhyodanaha. Dadhna odanaha. तृतीया विभक्त्यां दध्ना अस्ति सर्वदा तृतीया तत्पुरुषे पूर्वपदं तृतीया विभक्त्यां भवति दध्ना ओदनः ओदनः दध्योदनः दध्योदनः इत्युक्ते कर्ड रैस् कन्नडभाषायां किम् अस्ति मोसरन्न मोसरु means curds mahodaya. I thought it will be similar because in Telugu it is daddojana. Is that similar? Anna is there, but then for curds we say mosaru. Okay. So mosaranna means curd rice. Astu. Tamil bhashayaं किम् अस्ति? तैर् सादं. तैर् सादं. ओदनं नास्ति तत्र. More sadam. You have more also, no? She said something similar to more. अस्ति. दध्ना इत्युक्ते किम्? Mosaranna she said. दध्ना. Dadhana is curd. Is by curd, made of curd. तस्य प्रातिपदिकं किम्? Dadi. Dadi. दध्ना ओदनः इत्युक्ते रैस् वित् दधि दध्योदनः द्वितीयं क्षीरेण अन्नं क्षीरान्नं शाकैः अन्नं शाकान्नं ख न क अल्पप्राणः शाकैः अन्नं शाकान्नं सारी महाप्राणः न गुडेन धानाः गुडधानाः धानाः इत्युक्ते some grain धानाः धान्यं किमपि धान्यं एवमेव हर्षम् अस्ति वा In Gujarati we call coriander dhana. Dhana asti. Seeds of coriander. Is that where dhania comes from? Yeah, it's a coriander. Seeds of coriander, we call it gud dhana. Oh. Gud is jaggery and dhana is coriander seeds. So is that a dish? No, it's not a dish, but when we do the Ganpati Puja, vayam naivedyam dharitvati. Oh, evam va. To Ganesha. Astu. Dhanyavadah. Astu. Abhyasan kurmah. Prathamam samastapadam kurvantu. Rajashri Mahoday. Guruhu pitra sadrishaha bhavati. Pitra. Pitu sadrishaha. Pitru sadrishaha. Pitru sadrishaha. Rukarantam padam asti kila? Amma. Rohini Mahoday.
भगवद्गीता व्यासेन विरचिता भगवतेन गीता No. These two भग in blue. विश्रुता व्यासेन विरचिता व्यास विरचिता विरचिता भगवद्गीता अस्ति किल भगवद्गीता व्यास विरचिता अत्र तृतीया विभक्त्यन्तं पदं त प्रत्ययम् अत्र तृतीया प्लस सदृश एवं रामनारायण महोदय विष्णुः प्रह्लादेन न श्रूयते महोदय अस्तु प्रशांत महोदय श्रूयते वा भानुमहोदय भवान् म्यूट् मध्ये अस्ति इंटरनेट गतः इदानीं पुनरागच्छति तृतीयं पठतु कृपया विष्णुः प्रह्लादेन स्तुतः विष्णुः प्रह्लादस्तुतः प्रह्लादस्तुतः अत्रापि तृतीयान्तं त प्रत्यय प्रशांत महोदय धनिकस्य प्रासादेन सदृशं गृहम् अस्ति प्रासादेन क्षम्यतां प्रासादेन प्रासाद सदृशं प्रासाद सदृशं सत्यम् अत्र अपि तृतीया सदृश शारदा महोदय नकैः मेघैः मेघैः सारी मेघैः छन्नं गगनं नीलवर्णे अस्ति मेघच्छन्नं गगनं नीलवर्णे अस्ति उत्तमम् अर्थः कः गगनं नीलवर्ण the sky which is covered with सत्यम् is blue color. अत्रापि तृतीया विभक्ति त प्रत्यय रुक्मिणी महोदय महोदय सारी मया अवगतं नास्ति छन्नं इत्युक्ते कवर्ड विथ इत्यर्थः आवरणं so मेघैः छन्नं गगनं नीलवर्णे अस्ति how would it be possible I thought छन्नं would be the clear sky नीलवर्णे अस्ति not clear sky covered with जलमेघैः छन्नं गगनं नीलवर्णे अस्ति जलमेघैः छन्नं dark blue छन्नं रुक्मिणी महोदय नरसिंहेन हिरण्यकशिपुः नखैः भिन्नः नरसिंहेन हिरण्यकशिपुः नखभिन्नः
नखभिन्नः अत्रापि यदि नियमः कः अस्ति वदतु वक्तुं प्रयत्नं करोतु पूर्वपदं तृतीयविभक्त्याम् अस्ति उत्तरपदं सुबन्धं प्रथमविभक्त्यां तप्रत्यय तप्रत्यय हर्ष महोदय महोदय ऐ हेव् एकः द्वितीया तत्पुरुष अपि उत्तरपदं तप्रत्यये अस्ति अस्तु पुनः गच्छामः तत्र हर्ष महोदय वृष्टिसमये नद्याः जलं पङ्केन कलुषितं भवति पङ्ककलुषितः but it's a द्वितीया विभक्ति over here जलं भवति प्रथमा एव ओके कलुषितं जलं पङ्ककलुषितम् अत्रापि तृतीया प्लस त रामु महोदय रामु महोदय अस्ति वा I think he left. मधुमती महोदय ग्रीष्मकाले दध्ना अन्नम् आरोग्यकरम् ग्रीष्मकाले दध्योन्नम् आरोग्यकरम् दध्यन्नम् आरोग्यकरम् नियमः कः दध्यन्नम् मिश्रीकरण पदार्थं तृतीयान्त खाद्य पदार्थं व्यञ्जनं व्यञ्जनं नो चेत् मिश्रीकरण पदार्थं खाद्य पदार्थम् उत्तमं चैत्र महोदय पितः सह वाचा कलहं करोति पुनः प्रथमपदं पीतः सह वाचा कलहं करोति वाचा कलहं वाक्कलहं अत्र पूर्वपदं वाक् प्रातिपदिकं तृतीयान्तं सुबन्तं कलह इति उत्तरपदं नियमः प्रायः प्रथमनियमः द्वितीय प्रायः द्वितीय वा कलह सत्यं पूर्व सदृश सम ऊन कलह निपुण मिश्र सत्यं प्रथमनियमः खलु प्रथमनियमः सत्यं तदनन्तरं राजश्री महोदय पीतः गुडेन मिश्रम् औषधं रसनीयं भवति गुडमिश्रम् औषधं रसनीयं भवति नियमः चतुर्थ प्रथम चतुर्थे अस्ति चेत् एतत् खाद्यपदार्थं भवेत् मिश्र विल् बी इन् द पूर्वपद इन् तृतीया सो प्रथमनियमे मिश्र इति उत्तरपदे अस्ति पूर्व सदृश सम ऊन कलह निपुण मिश्र मिश्र पूर्वपदे अस्ति चेत् चतुर्थः नियमः मिश्र इति पदं न दृश्यते मिश्रीकरण पदार्थं that which is mixed by which something else is mixed तदर्थः मिश्र इति पदं साक्षात् न दृश्यते अवगतं वा
So, The mixed with Guda, some dhana is mixed with Guda. So, it is not saying Guda, Guda is not in the Mishra. Mishra iti padam nasti atra. Parantu prathame niyame Mishra iti padameva drushyate. Gudena Mishra. Astu. Idanim avagatam va? Astu, Mahodaya. Ah. Mahodaya, I have one doubt. Pruchhat. So, Tatpurusha Samasa Atra Drishyate Sarvani Tatpurusha Padani Visheshya Padam Bhavati va. एवमेव भासते वाक्कलहं सह न वाक्कलहं न तत्र नकैः तत्र वाक्कलहं कथं कस्य विशेषणमस्ति न तद् न महोदय नखभिन्नः नरसिंहः सर्वदा सत्यं सर्वदा विशेषणं भवति इति न वक्तुं शक्नुमः वाक्कलहम् इति विशेषणं नास्ति अहं दध्यन्नं खादामि चिन्तयतु तत्र विशेषणं नास्ति so it can be but it is not necessary that it is a visheshana अस्तु इदानीं विग्रहवाक्यं वदतु रोहिणी महोदय गृहिणी अतिथ्यर्थं हरिद्रान्नं पचति अतिथ्यर्थं हरिद्रा अन्नं तृतीया विभक्त्यां हरिद्रा किं भवति हरिद्रया सत्यम् उत्तमम् अत्र चतुर्थः नियमः मिश्रीकरणपदार्थः खाद्यपदार्थः प्रशांत महोदय कृष्णस्य चन्द्रसदृशं मुखम् अस्ति कृष्णस्य सदृशं चंद्र make it into तृतीया विभक्ति चंद्रेण सदृशं मुखम् अस्ति चंद्रेण सदृशं चंद्रसदृशं प्रथमः नियमः सदृश इति उत्तरपदे अस्ति शारदा महोदय तपोजितः इन्द्रः स्वर्गं पालयति तपोजितः इन्द्रः स्वर्गं पालयति इन्द्रस्वर्गं पालयति तपोजितः इन्द्रस्वर्गं पालयति तपोजितः इत्यस्य विग्रहवाक्यं किम् तपेन जितः तपेन जितः वा तपसा जितः इन्द्रस्वर्गं प्रातिपदिकं किं तत्र तपस् सकारान्त तपस्पदम् उत्तमम् अस्तु समयः अभवत् अत्र समापयामः अन्यानि अग्रे कुर्मः I was hoping to finish this today. Chinta nasti. Can you all stay for 5 more minutes? I want to finish this. We can move on to the next topic. Astu. Jhatiti kurmah. Mahodaya. Karotu Sharada Mahodaya Anantaram Rukmini Mahodaya. Abhyasah Tritiya Tatpurushaha Vigraha Vakyam. We are doing the fourth one. Oh, yeah. Okay, I'm sorry. Bharatam
भारतं स्वर्गसदृशी भूमिः। स्वर्गेन सदृशी, स्वर्गसदृशी। सत्यम्। अत्र प्रथमः नियमः तृतीया विभक्ति प्लस सदृश। हर्ष महोदय। रक्षकेण दण्डप्रहृतः चोरः रोदिति। दण्डेन प्रहृतः। दण्डेन प्रहृतः। तृतीया विभक्ति प्लस त प्रत्यय। मधुमती महोदय। अहं प्रतिदिनं मध्याह्ने पादोने एकवादने भोजनं करोमि। पादोने, so ऊने पाद इति पाद प्लस पाद ऊन। परन्तु पूर्वपदं तृतीया विभक्त्यां भवेत् किल। पादेन ऊन, पादेन ऊन। पादेन ऊन पादोन। अत्र पादोने अस्ति, सप्तमी विभक्त्याम् अस्ति। पाद। What to do? So tasmin or what will come? पादेन ऊनं तस्मिन् पादोनं तस्मिन्। अत्र मध्याह्ने अपि समासः अस्ति, स्मरति वा? Let the speaker speak, please. प्रथमा तत्पुरुष समासः। विग्रहवाक्यं किम्? मध्यम अह्नः। अत्रापि सप्तमी विभक्त्याम् अस्ति किल। मध्यम अह्नः तस्मिन्। मध्यम अह्नः तस्मिन्। चैत्र महोदय। मदान्धः रावणः राम हतः। मदान्धः, मदेन अन्धः। मदेन अन्धः। अन्धः, मदेन अन्धः। अत्र मदेन अन्धः नियमः प्रायः द्वितीया नियमः वा? हेतुवाचः इति अहं चिन्तयामि। तृतीया नियमः अस्तु। द्वितीय नियमे कर्ता वा करणं वा? त प्रत्यय अस्ति। उत्तरपदं त प्रत्ययान्तं भवति। अन्धः इति न। अन्धः अत्रैव अस्ति, उदाहरणे अस्ति। आमाम् आम्। तृतीया रामहतः। रामहतः, रामेण हतः। नियमः अत्र रामेण हतः। हतः अत्र तृतीया न, just now we saw द्वितीया वा? त प्रत्यय। आम्, द्वितीया नियमः। द्वितीयः नियमः सत्यम्। अत्र एकं स्मरन्तु, रामहतः अस्ति। वयं हतरावणः इति दृष्टवन्तः, स्मरन्ति वा? तस्य विग्रहवाक्यं किम्? हत रावणः। हत रावणः रामेण रावण हतः खलु?
तत्र विग्रह The killed Ravana, the one who was killed, the dead Ravana. Mrita Ravana. तत्र विग्रहवाक्यं किं कीदृशसमासः बहुव्रीहि समासः महोदय. विग्रहवाक्यं किम् अत रावण अत हतः रावणः येन सह. उत्तमं हतः रावणः येन सह. हत रावणः परन्तु अत्र हतः इति उत्तरपदे अस्ति रामहतः अस्ति. यदि अत्र रावणहतः अस्ति चेत् रावणेन हतः अर्थः भिन्नः. So this is why it's important to remember the which krama. So whether the pratyaya comes as purvapada or uttarapada, that makes a big difference in the artha. Rajeshri. Raghuvansham Kalidasa Pranitam. Raguna. न ये द्वितीयपदस्य. Oh, क्षम्यतां महोदय. कालिदास प्रणीतं कालिदासेन प्रणीतं सत्यं कालिदासेन प्रणीतं. तृतीय विभक्ति प्लस त प्रत्यय प्रणीत. अन्तिमं रोहिणी महोदय. निदागम्लानानि निदागम्लानानि सस्यानि निदागम्लानानि ओके निदागम्लानानि सस्यानि वृष्टेः अपेक्षां कुर्वन्ति. निदाघ इति पूर्व. निदागेन म्लानानि. सत्यं निदाघेन म्लानानि. निदाघ इत्युक्ते आतपः. For want of water. आतपः हीट. आतपः. म्लानानि इत्युक्ते जलस्य अभावः. जलस्य अभावः. उत्तमम्. एवमेव धन्यवादः. समापयामः. मङ्गलश्लोकं कृत्वा समापयामः. तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु. रुक्मिणी महोदय कृपया मङ्गलश्लोकं करोतु. पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्तिः शान्तिः शान्तिः. सर्वे भवन्तु सुखिनः. सर्वे सन्तु निरामयाः. सर्वे भद्राणि पश्यन्तु. मा कश्चित् दुःखभाग् भवेत्. ॐ शान्तिः शान्तिः शान्तिः. धन्यवादः महोदय. सर्वेभ्यः धन्यवादाः.